वीणाक्षरसमाम्नायमधिगम्येश्वरात् कृत्स्नं व्याकरणनिरोधं तस्मै बान्धवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं दान्यं सूत्रकारं च प्रणतोऽस्मि। ओं नमः पाणिनिकात्याय पतञ्जलिभ्यः शुद्धविद्या सम्प्रदायकर्तृभ्यो नमः शुद्धोऽन्यो भूत्वा। एतावता अस्माभिः के विषयाः अधीताः? प्रधानकर्म अप्रधानकर्म इति विषयः मुख्यतया अधीतः। तत्र अकथितं च इति सूत्रेण कर्मसंज्ञा यस्य भवति तद् अप्रधानं कर्म इति पूर्वस्यां कारिकायाम् अधीतं। प्रधानकर्म कथितं यत् क्रियायाः प्रयोजकं तत्सिद्धये क्रियायुक्तम् अन्यत्तु अकथितं स्मृतम् इति पूर्वम् अधीतः अयं विषयः। अनन्तरं किं बोधयते? अकथितं च इति सूत्रस्य व्याख्याने भाष्ये कौमुद्यां सर्वत्रापि धातवः परिगणिताः सन्ति। तत्र मतभेदाः सन्ति। केचन 16 इति वदन्ति, केचन 12 इति वदन्ति, तथा मतभेदाः सन्ति। भाष्ये तस्मिन्नेव प्रसङ्गे किञ्चित् श्लोकस्वरूपमेकं वयं पश्यामः। किं तदिति अत्र दत्तं पश्यन्तु। मूले मूलन व्याख्यायां दत्तं। प्राक्तनकारिकाया वर्तते, तस्या समापनात् परम् एका कारिका इव दृश्यते। इदानीम् इति नीवह्योर्हरतेश्चापि गत्यर्थानां तथैव च द्विकर्मकेषु ग्रहणं द्रष्टव्यमिति निश्चयः। कः अर्थः एतस्य इति चेत् नीवह हृ गत्यर्थक एतेषु द्विकर्मकत्वं वक्तव्यम्। नीवह हृ इति गत्यर्थकाश्च ये सन्ति तेषां द्विकर्मकेषु ग्रहणं द्रष्टव्यम्। द्विकर्मकेषु नाम द्विकर्मकाः धातवः ये सन्ति तत्र एतेषां सर्वेषां ग्रहणं कर्तव्यम् इति वदति। द्विकर्मकाः धातवः के इति चेत् अकथितं च इति सूत्रे एव परिगणिताः। दुः याच पच दण्ड इति धातवः केचन उक्ताः। तेषु धातुषु नीवह हृ एतेषाम् एवं गत्यर्थानां तथैव च नाम गतिबुद्धिप्रत्यवसानार्थ इति सूत्रे ये परिगणिताः तेषां च द्विकर्मकेषु ग्रहणं द्रष्टव्यं। द्विकर्मकेषु एतेषां ग्रहणं द्रष्टव्यम् इति भाष्ये किञ्चिदुक्तम्। इति भाष्योक्तं व्याचष्टे तस्य व्याख्यामधुना अस्यां कारिकायां प्रदर्शयते। दुह्यादिवन्नयत्यादौ कर्मत्वमकथाश्रयम् आख्यातानुपयोगे तु नियमाच्छेषयिष्यते। दुह्यादिवन्नयत्यादौ नयत्यादौ नयति वहति हरति एतेष्वपि दुह्यादिवत् नाम दुः याच पच दण्ड तेषां यथा तथैव एतेषामपि किं कर्मत्वमकथाश्रयम्। कर्मत्वमकथाश्रयं नाम अविवक्षितस्य कर्मत्वं कर्मसंज्ञा प्रवर्तते। अविवक्षितस्य कर्म अविवक्षितं किम् अपादानादिभिः अविवक्षितं यत् तस्य कर्मत्वं प्रवर्तते इति। दुह्यादिवत् नयत्यादौ कर्मत्वमकथाश्रयम् आख्यातानुपयोगे तु नियमाच्छेषयिष्यते। आख्यातानुपयोगे नाम अकथितं च इति सूत्रस्य व्याख्यावसरे तत्र केचन धातवः एव परिगणिताः। किमर्थं नाम सर्वत्रापि
अविवक्षायां कर्मसंज्ञा न स्यात् इति अविवक्षितापादानादिषु धात्वन्तरेषु कर्मसंज्ञानिवर्तनाय अपाकरणाय परिगणनं कर्तव्यमिति तत्र पठितम्। पुनः वदामि, अकथितं च इति सूत्रे केचन धातवः एव उक्ताः, तेषु धातुषु प्रयुक्तेषु अपादानादीनाम् अविवक्षायां कर्मसंज्ञा भवति इत्यधीतम् अस्माभिः। किमर्थम् एतेषु धातुषु प्रयुक्तेष्वेव इति प्रश्ने समाधानं किम् उक्तम्? अन्येषां धातूनां प्रयोगे तु अपादानादीनाम् अविवक्षा अस्ति चेदपि कर्मसंज्ञा न स्यात्। उदाहरणं नटस्य गाथां शृणोति इति उदाहरणं। नटस्य गाथां शृणोति, अत्र नट इत्यस्य अपादानस्य अविवक्षायां षष्ठी विभक्तिः शेषे अर्थे कृता। यदि अकथितं च इति सूत्रे धातवः न परिगणिताः तर्हि कः क्लेशः? अत्रापि नाम नटस्य गाथां शृणोति इति प्रसङ्गेपि अपादानस्य अविवक्षायाम् अकथितं च इति सूत्रेण कर्मसंज्ञा स्यात्। अत्र विषयः अवगतो वा? अन्यथा पश्यामः। एषः एव विषयः पुनः प्रकारान्तरेण पश्यामः। केचन विषयाः सन्ति अत्र वक्तव्याः। सामान्यतया कारकं नाम किमिति अधीतं? क्रियायाम् एतेषां यथा उपयोगः भवति तदाधारेण एतेषां कर्म द्रव्याणां कारकसंज्ञा भवति। तदपि द्रव्यं कथं क्रियायाम् उपयुज्यते इति कृत्वा तस्यापि कारकस्य विशिष्टा काचित् संज्ञा भवति। कर्मसंज्ञा, कर्तृसंज्ञा, सम्प्रदानसंज्ञा इति कारकस्यैव पुनः विशिष्टाः संज्ञाः भवन्ति इति पूर्वम् अधीतम्। एतेषां विवक्षा अविवक्षा इति तत्रापि कश्चन अंशः अस्ति ज्ञातव्यः। यदि कर्मणः विवक्षा, कर्तृत्वस्य विवक्षा, करणस्य विवक्षा, तर्हि तेषु अर्थेषु याः विभक्तयः उक्ताः ताः विभक्तयः तत्र भवन्ति। यदि तत्र कर्मणः विवक्षा न कृता, कर्तुः विवक्षा न कृता, सम्प्रदानस्य विवक्षा न कृता, तर्हि काः विभक्तयः भवन्ति? अपादानादीनाम् अविवक्षा नाम कारकाणाम् अविवक्षा या वर्तते तस्यापि शेषत्वमिति व्यवहारः। स्पष्टं वा? तस्यापि शेष इति पदेन व्यवहारः। शेषे षष्ठी इति सूत्रे शेषपदस्य अर्थव्याख्याने एवं वदति, कारकाणाम् अविवक्षा अपि शेषत्वेन अत्र स्वीक्रियते। कारकाणां प्रातिपदिक कारक भिन्नं यत् तत् शेषम् इति उच्यते। उक्तादन्यः शेषः। प्रातिपदिकार्थे विभक्तयः उक्ताः, कारकेषु अर्थेषु विभक्तयः उक्ताः, तदितरः यः अवशिष्टः सः शेषः। यदि कारकस्यापि विवक्षा तत्र न क्रियते तर्हि तस्यापि शेषत्वेनैव ग्रहणम्। अतः तस्मिन् शेषे अर्थे षष्ठी विभक्तिः भवति। उदाहरणं प्रसिद्धम् उदाहरणं सर्वदा तदेव दीयते। मातरं स्मरति, मातुः स्मरति। बहूनि उदाहरणानि सेत्स्यन्ति अस्ति। मातरं स्मरति, मातुः स्मरति। स्मृधातु निरूपित स्मृ इति क्रियायां कर्तुः अत्यन्तमीप्सिततमं वर्तते इति कृत्वा मातुः कर्मसंज्ञा कृता। अतः कर्मणि द्वितीया विभक्तिः अनुक्ते कर्मणि, तेन मातरं स्मरति, पुत्रः मातरं स्मरति इति निष्पन्नम्। यदा अत्र कर्मणः विवक्षा एव न, कर्मसंज्ञा अस्ति अत्र इति वक्तुमेव नेच्छति। साक्षात् अत्र माता वर्तते, तद् स्मरणक्रिया अस्ति। मातृ इत्यस्य कर्मसंज्ञायाः अविवक्षा, तदा का विभक्तिः भवति? षष्ठी विभक्तिः भवति। किमर्थं? शेषत्वात्।
एतावत् अवगतं वा? उक्तं वा किमपि न श्रुतमेव मया, नाम न श्रूयते। मध्ये कश्चन अवरोधः आगतः। पूर्वं यदुक्तं तावत् अवगतं वा इति। कर्मणः अविवक्षायां षष्ठीविभक्तिः कृता, अतः मातुः स्मरति इति निष्पन्नम्। स्पष्टं खलु इदम्? एवं च वाक्यस्य अर्थः कः भवति तत्र पूर्वमपि? मातृसम्बन्धि स्मरणं, तावानेव अर्थः। मातुः स्मरति नाम यदि मातरं स्मरति तर्हि मातृकर्मक स्मरणम् इति अर्थः। अन्यथा मा चिन्तयेत्, किन्तु तेलुगु भाषायां कथम् उच्यते मातुः स्मरति इत्यत्र अर्थः कः? तत्र सर्वासु भाषासु सा प्रक्रिया भवेदिति नास्ति। अवगतं? कर्मणः विवक्षा अस्ति चेत् षष्ठी इति संस्कृतभाषायां सम्प्रदायः। अस्तु। आन्ध्रभाषायां तु बहुत्र अस्माभिः चतुर्थी सम्प्रदानादिषु अर्थेषु बहुत्र षष्ठीविभक्तिः क्रियते। सः सम्प्रदायः पुनः अन्यस्यां भाषायां भवेदिति नास्ति। तर्हि भिन्न उदाहरणं दीयतां तत्र तेलुगु भाषायां यत्र भेदो वर्तते। भेदः तर्हि कथं? रामस्य सीता दीयते इति चिन्तयन्तु। रामस्य सीतां ददाति, परन्तु तादृशः अर्थः संस्कृते साक्षात् श्रवणेन रामस्य सीतां ददाति नाम कः अर्थः इति संशयः स्यात्। आन्ध्रभाषायां तस्य अवगमनं किं बहु क्लेशं विना सरलतया అవగంతుం శక్య. రామునికి సీతనిచ్చారు, ఇస్తున్నాడు. రామాయేవ కిల తత్రాపి తదేవ ఖలు ఉక్తం పూర్వం సంప్రదానస్య అవివక్ష అతః షష్ఠి. परन्तु आन्ध्रभाषायां तु सम्प्रदानादिषु अर्थेषु षष्ठी प्रयोगेषु एव प्रसिद्धा अस्ति. तत्र सम्प्रदानस्य अविवक्षा अतः षष्ठी इति न. मातरं स्मरणं मातुः स्मरणं को अर्थभेदः? तदेव खलु सुमति अधुना उक्तवती, मातरं स्मरति, मातरं स्मरणम् इति न. पुनः स्मरणम् इति कृदन्तप्रयोगः क्रियते चेत् मातरम् इति प्रयोक्तुं न शक्यते. तत्र यदि कृदन्तस्य प्रयोगः तर्हि सर्वदा षष्ठी एव भवेत्, मातुः स्मरणं. तिङन्तप्रयोगे तु भेदः, मातरं स्मरति मातुः स्मरति. अर्थे कः भेदः नाम कर्मत्वं वक्तुं नेष्टम्, ईप्सितमत्वम् अस्ति इति वक्तुं नेच्छति. केवलं मातरं स्मरति इत्यस्य अर्थः ईप्सिततम मातृकर्मकं स्मरणं. भावः यद्यपि समानः स्यात् परन्तु शाब्दबोधे भेदः अस्ति. मातुः स्मरति नाम मातृसम्बन्धि स्मरणक्रिया इति, कर्मत्वेन विवक्षा नास्ति. तर्हि अहं लेखनस्य क्रीणामि इति वक्तुं शक्यते वा? लेखनस्य क्रीणामि, लेखनीं क्रीणामि इति वा? सत्यम्, तत्रापि अविवक्षा वर्तते। भवतु, परन्तु यः शृणोति तेनापि अवगन्तव्यं खलु। मातुः स्मरति इत्यत्रापि अस्माकं स एव क्लेशः, नाम न जाने तत्र कथं साधयामः इति। एतादृशानि उदाहरणानि बहूनि एकत्रीकर्तव्यानि, तदा वयं, यतोहि संस्कृतभाषायामपि तादृशानि उदाहरणानि प्रसिद्धानि दृश्यन्ते, कर्तव्यानि तानि प्रयोगेषु काव्येषु कुत्र वर्तन्ते इति दृष्ट्वा तानि कर्तव्यानि. मातुः स्मरति इत्यत्र तथा भावः यतोहि अस्माभिः किमर्थं नानुभूयते नाम सर्वदा श्रुतमिति कारणेन स्यात्. लेखन्यां कस्य वयं विक्रोशामः इति, कम् इति भवेत्, कम् इति भवेत् किल? तत् मया किं चिन्तितं, तत्र कस्य नाम वयं विक्रोशामः इति चिन्तितं. नाम इति पदम् अनुक्तमस्ति, किन्तु तत्र प्रायः तत्पदम् अत्याहार्यं करणीयम् इति चिन्तितम्.
न एवमपि कम् इति अर्थः। अस्तु अस्तु। एवम् इतोपि प्रश्नाः तत्र पृष्टाः शाब्दिकपरिषदि, ते द्रष्टव्याः एकवारं। तादृशाः प्रश्नाः ये पृष्टाः ते एकत्रीकर्तव्याः। उदाहरणानि समाधानान्यपि तत्र एवमेव उक्तानि। सम्प्रदानस्य अविवक्षायां षष्ठी, शेषत्वे षष्ठी इति समाधानान्यपि उक्तानि। तानि एकत्रीकर्तव्यानि तावदेव। सन्ति उदाहरणानि बहूनि तादृशानि। सर्वैः एषः विषयः अवगतः खलु? अधुना एष सर्वोऽपि प्रसङ्गः कुतः आगतः? कर्म शेषत्वविवक्षायां षष्ठी भवति इति जानीमश्चेत् अत्र किं वक्तुमिच्छति इति ज्ञातुं शक्नुमः। प्रसङ्गः कः? दुह्यादिषु द्विकर्मकेषु धातुष्वपि नीवह्यादीनां ग्रहणं कर्तव्यम्, अतः तेष्वपि द्विकर्मकत्वं भवति। तेषु धातुषु प्रयुक्तेष्वपि द्विकर्मकत्वं सिद्ध्यति इति पूर्वार्थस्य अभिप्रायः। द्वितीयार्थः कः वर्तते? आख्यातानुपयोगे तु नियमात् शेषयिष्यते। आख्यातानुपयोगे तु नियमात् शेषयिष्यते। नटस्य गाथां शृणोति इति उदाहरणम्। अस्याः द्वितीयार्थस्य उदाहरणं किं वर्तते? नटस्य गाथां शृणोति। कः अर्थः एतस्याः इति चेत् आख्यातानुपयोगे, अनुपयोगे, आख्यातोपयोगे इति एकं सूत्रं वयम् अपादानसंज्ञाप्रकरणे पठामः। प्रकरण नाम प्रसङ्गः इति अर्थः। आख्यातोपयोगे इत्येकं सूत्रं वर्तते। तेन सूत्रेण अपादानसंज्ञा विधीयते। उपाध्यायात् व्याकरणम् अधीते इति वा कथञ्चित् तत्र उदाहरणं भवति। आख्यातोपयोगे तेन अपादानसंज्ञा, अपादाने पंचमी विभक्ति। अत्र किं वदति? आख्यातानुपयोगे तु, उपयोगः नाम कः इति चेत् नियमपूर्वकविद्यास्वीकारः इति तत्र व्याख्यां करोति कौमुद्याम्। उपयोगः नाम कः? नियमपूर्वकविद्यास्वीकारः। सर्वदा यः नियमः उक्तः विद्यास्वीकाराय, तं नियमम् अनुसृत्य विद्याम् आर्जयति इति। तादृशः यदि अर्थः विवक्षितः तर्हि आख्यातस्य, आख्यात नाम यः वक्ता, यः बोधयति, तस्य अपादानसंज्ञा। अतः उपाध्यायस्य अपादानसंज्ञा, अपादाने पंचमी, उपाध्यायादधीते इति निष्पन्नम्। अत्र किं वदति? आख्यातानुपयोगे, तत्र उपयोगः नास्ति। उपयोगः नास्ति, प्रयोजनं नास्ति इति न चिन्तनीयम्। उपयोगः नास्ति नाम प्रयोजनं नास्ति इति नार्थः। कः तत्र यः उपयोगः नाम नियमपूर्वकविद्यास्वीकारः इति अर्थः उक्तः, सः अर्थः। तस्य अभावे आख्यातस्य शेषः इष्यते। शेषः नाम शेषार्थे षष्ठी इष्यते। कुतः? नियमात्। कः नियमः? दुह्यादिषु धातुषु प्रयुक्तेष्वेव कर्मत्वं, द्विकर्मकत्वं, गवादीनाम् अपादानविवक्षायां कर्मसंज्ञा सिद्ध्यति इति नियमात्। तदितरत्र अपादानादीनाम् अविवक्षायामपि कर्मसंज्ञा न भवति, अपितु शेषत्वात् षष्ठी विभक्तिः भवति इति द्वितीयार्थस्य अभिप्रायः। पुनः पश्यन्तु। आख्यातानुपयोगे तु नियमात् शेषयिष्यते। आख्यातानुपयोगे नाम नटस्य गाथां शृणोति। अत्र नटात् शृणोति इति न भवति, यतोहि तत्र नियमपूर्वक विद्यास्वीकाराभावात् नटस्य अपादानसंज्ञा न, तस्य अपादानत्वाभावात् अकथितं च इति सूत्रेण कर्मसंज्ञापि न भवति।
किमर्थं तत्र शेषत्वात् षष्ठी कुतः दुह्यादिष्वेव इति नियमात् दुह्यादिषु धातुषु प्रयुक्तेष्वेव अपादानादीनाम् अविवक्षायां कर्मसंज्ञा भवति इति नियमात् तदितरत्र नायं नियमः अथवा कर्मसंज्ञा न भवति श्रु इति धातुः दुह्यादिषु नान्तर्भवति इति कारणेन तस्य धातोः प्रयोगे तु कर्मसंज्ञा न भवति अकथितं च इति सूत्रेण गाथा इत्यस्य तु कर्मसंज्ञा भवति कर्मसंज्ञा कुत्र न भवति इति वदति नटस्य न भवति इति वदति न तु गाथायाः गाथा इत्यस्य कर्मसंज्ञा तु अस्त्येव केन कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा विषयः कुत्र विचार्यते अकथितं च इति सूत्रेण या कर्मसंज्ञा सा भवति न वा इति न भवति कुतः नियमात् अतः किं भवति शेषत्वे षष्ठी एव भवति इति वदति एतस्याः कारिकायाः अर्थः अवगतो वा सर्वैः अनन्तरं वदति तदेवं प्रधानेतरभावेन कर्मभावः उक्तः केचित्तु प्रधानमेकमेव इदं कर्म इत्याहुः तथा हि एतावता अस्माभिः किम् अधीतं प्रधानकर्म अप्रधानकर्म इति कर्मणः द्विधा भेदाः सन्ति यस्य तु प्रयोजकत्वं वर्तते क्रियायां तस्य प्रधानत्वं यस्य तादृशं नास्ति तदा कथितं भवति अप्रधानं भवति इति प्रागधीतम् अधुना केषाञ्चिन्मतमिति मतान्तरं दर्शयति केचित्तु प्रधानमेकमेव इदं कर्म इत्याहुः केचन किं वदन्ति एकमेव कर्म तद् प्रधानं न तु प्रधानकर्म अप्रधानकर्म इति कर्मणः भेदौ न स्तः इति वदति किमपि पृच्छन्ति वा केचन महोदय मिथिलेषु वदतु वदतु उपाध्यायात् गाथां शृणोति इत्यत्र तत्रापि किमुक्तं केवलम् उपाध्याय नट इति पदपरिवर्तनेन न विषयः कः नियमपूर्वकविद्यास्वीकारः अस्ति वा न वा इति विषयः अवगतम् अत्र तु नियमपूर्वकं विद्यास्वीकारः यदि तादृशः प्रसङ्गः अस्ति तर्हि तु अपादानसंज्ञा अपादाने पञ्चमी भवति तत्र नास्ति क्लेशः अवगतम् नियमपूर्वकविद्या गाथा नाम का वर्तते यथा लोके पूर्वं तु आसीत् हरिकथा एवं यक्षगान वीथिनाटक एवं गाथाः श्रावयन्ति ते आगत्य नटाः वा अन्ये केऽपि आगत्य तथा श्रावयन्ति अतः तत्र नियमपूर्वकस्वीकारः एव वक्तुं न शक्यते किमर्थं सः एकस्मिन् दिने एकस्मिन् ग्रामे श्रावयति अपरस्मिन् अन्यस्मिन् ग्रामे श्रावयति अतः नियमपूर्वकविद्यास्वीकारः तदा तत्र न भवति यदि स एव नटः अन्यं कमपि शिष्यं बोधयति एवं पाठ गाथा श्रावणीया इति गाथायाः पाठं तत्र शिष्यं बोधयति तर्हि नियमपूर्वकविद्यास्वीकारः तस्मिन् शिष्ये भवति यः अनन्तरं गाथां नटः भविष्यति गाथां च श्रावयिष्यति स्पष्टं वा भेदः अवगतो वा अत्र पश्यन्तु अधुना अत्र किं वदति केचन किं वदन्ति प्रधानकर्म अप्रधानकर्म इति कर्मद्वयं नास्ति एकमेव कर्म तत् प्रधानमेव अर्थात् अकथितं च इत्यनेन विधीयमानकर्म अपि प्रधानमेव कर्म तद् अप्रधानं न भवति इति एतेषां केषाञ्चन अभिप्रायः तदधुना निरूपयति
केचित्तु प्रधानमेकमेव इदं कर्म इत्याहुः कथं विषयः अवगतः अत्र कः उच्यते इति पूर्वम् अकथितं च इत्यनेन विधीयमाना कर्मसंज्ञा तु प्रधानभूता इति अधीतं परन्तु केचन किं वदन्ति तस्यापि प्रधानत्वमेव अस्ति इति वदन्ति कथम् इति अस्यां कारिकायां बोधयति अन्तर्भूतनिजर्थानां दुह्यादीनां निजन्तवत् सिद्धं पूर्वेण कर्मत्वं निजन्ते नियमस्तथा अन्तर्भूतनिजर्थानां दुह्यादीनां निजन्तवत् सिद्धं पूर्वेण कर्मत्वं निजन्ते नियमस्तथा अन्तर्भूतनिजर्थः नाम कः निच् इति कश्चन प्रत्ययः तस्य प्रेरणार्थप्रयोजकत्वं भवति इति सर्वे जानन्ति तत् प्रयोजको हेतुश्च इति तस्य प्रयोजकस्य कर्तुः हेतुसंज्ञापि भवति इति प्रागधीतम् अतः यः प्रयोजकः अथवा तत्र प्रेरणा भवति तदा अस्माभिः निच् प्रत्ययः क्रियते कश्चन ग्रामं गच्छति अन्यः कश्चन ग्रामं गन्तुं एतं प्रेरयति तदा गम इत्यस्मात् निचि गमयति इति निष्पन्नं वदति तं कश्चन प्रेरयति वादयति एवं पचति कश्चित् अथवा काचित् प्रेरयति तर्हि पाचयति इति प्रेरणा अस्ति चेत् निच् प्रत्ययः क्रियते अत्र किं वदति अन्तर्भूतनिजर्थाः नाम के इति चेत् निच् प्रत्ययं विना तदर्थबोधकाः निच् प्रत्ययः अस्ति चेत् प्रेरणा अस्ति इति ज्ञातुं शक्नुमः निच् प्रत्ययं विनापि तमर्थं यत्र बोधयन्ति तदा वदन्ति अन्तर्भूतनिजर्थाः निचं विना तस्य यः अर्थः सः तस्मिन् धातौ अन्तर्भूतत्वेन वर्तते तस्मिन् धातौ अस्ति इति तथा तादृशाः दुह्यादयः तेषां निजन्तवत् निजन्ते यथा व्यवस्था तथैव एतेषां प्रयोगेऽपि कथं सिद्धं पूर्वेण कर्मत्वं निजन्ते नियमस्तथा किं वदति सिद्धं पूर्वेण कर्मत्वं नाम कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मत्वं कर्मसंज्ञा सिद्धं सिद्धा निजन्ते नियमस्तथा निजन्ते यदि निजन्ते नियमस्तथा इति पुनः वदिष्यामि एतावत्पर्यन्तं पश्यन्तु अन्तर्भूतनिजर्थानां दुह्यादीनां निजन्तवत् सिद्धं पूर्वेण कर्मत्वं दुह्यादयः ये धातवः द्विकर्मकाः इति उक्ताः तत्र ते अकथितं च इति सूत्रेण कर्मसंज्ञाया च निरूपिता तस्य अप्रधानत्वमिति एतावत्पर्यन्तम् अधीतं परन्तु तन्न केषाञ्चन मते अन्यथा वर्तते कथम् अकथितं च इति सूत्रेण कर्मसंज्ञा न भवति तत्र गवादीनां तेषामपि प्रधानत्वमेव कथं कर्तुरीप्सिततमं कर्म इति सूत्रेणैव कर्मसंज्ञा सिद्ध्यति अतः तेषां प्रधानकर्मत्वम् इति उक्तं कथं तेषां कर्तुरीप्सिततमं कर्म इति भवति इति चेत् अन्तर्भूतनिजर्थत्वात् दुह्यादयः ये धातवः द्विकर्मकाः तेषु धातुषु निचं विना निजर्थबोधकत्वम् अस्ति इति कृत्वा तेषां प्रयोगे निजर्थनिरूपित कर्मत्वमेकं केवल निजरहितधातुनिरूपित कर्मत्वमेकम् इति उभयत्रापि कर्तुरीप्सिततमं कर्म इति सूत्रेणैव कर्मसंज्ञा सिद्ध्यति इति बोधयति उदाहरणं पश्यन्तु गां दोग्धिपयः इति अस्ति खलु अत्र दुहधातुः प्रयुक्तः पयस् इत्यस्य तु कर्तुरीप्सिततमं कर्म इति सूत्रेणैव कर्मसंज्ञा सिद्धा गौः यः वर्तते गोः कर्मसंज्ञा तु कर्तुरीप्सिततमं कर्म इति सूत्रेण न कथितं च इति सूत्रेण भवति कुतः वस्तुतः गोः अपादानत्वं तस्य विवक्षायां दुहधातुप्रयोगे अकथितं च इति सूत्रेण कर्मसंज्ञा कर्मणि च द्वितीया अतः गां दोग्धिपयः इति निष्पन्नम् इति एतस्याः सामान्या व्यवस्था अतः गोः इत्यस्य कर्मसंज्ञा या वर्तते
तत् कर्म तु अप्रधानभूतकर्म इति अधीतम्। अधुना किं वदति? तदपि प्रधानकर्म। कथं? तत्रापि कर्तुरीप्सिततमं कर्म इति सूत्रेणैव कर्मसंज्ञा सिद्ध्यति। कथं तत्र कर्तुरीप्सिततमम् इति गोः कर्मसंज्ञा सिद्ध्यति इति चेत् वदति, दुह इत्यत्र व्यापारद्वयं वर्तते। एकः व्यापारः प्रयोजकः, अन्यः प्रयोज्यः। प्रयोजकः प्रयोज्यः नाम स्मरन्ति खलु? यः प्रेरयति तस्मिन् विद्यमानः एकः प्रयोजकव्यापारः, यं प्रेरयति प्रयोज्यः तस्मिन् विद्यमानः व्यापारः इति प्रयोजकनिष्ठः प्रयोज्यनिष्ठः। तादृशः व्यापारः दुहादिष्वपि धातुषु वर्तते। तेन व्यापारद्वयम् अतः फलद्वयम् अतः उभयत्रापि फलद्वयस्य केन कर्मसंज्ञा? कर्तुरीप्सिततमं कर्म इति सूत्रेणैव कर्मसंज्ञा। अतः उभयोः अपि कर्मणोः प्रधानत्वमेव सिद्ध्यति इति तेषाम् अभिप्रायः। स्पष्टो वा अयम् अर्थः? अन्तिमां पङ्क्तिं पश्यन्तु। निजन्ते नियमस्तथा। एतस्य अर्थः कः इति चेत् अधुना प्रश्नः भवति, गतिबुद्धिप्रत्यवसानार्थ इति सूत्रमेव नापेक्षते। एवं यदि स्वीकुर्वन्ति अन्तर्भावित निजम् आधारीकृत्य कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इति सूत्रेणैव गवादीनां कर्मसंज्ञा सिद्धा इति उक्तं खलु। एवं चेत् ये केऽपि निजन्ताः धातवः तेषां प्रयोगे एकस्य तु प्रयोजकव्यापारत्वात् तदाश्रयत्वात् कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इति, अन्यस्य प्रयोज्यव्यापारात् जन्यत्वात् तस्यापि कर्तुरीप्सिततमं कर्म इत्यनेनैव कर्मसंज्ञा सिद्ध्यति। अतः गतिबुद्धि इत्यादि सूत्रं कुतः इति प्रश्नः। एषः प्रश्नः, तस्य समाधानं पूर्वम् अधीतं। गतिबुद्धिप्रत्यवसानार्थ इति सूत्रे किं तत् सूत्रं नियमसूत्रम् अथवा विधिसूत्रम् इति कश्चन प्रसङ्गः बालमनोरमायाम् अधीतः। सः अत्र स्मार्यते। यथा उदाहरणं पश्यन्तु। चैत्रः ग्रामं गच्छति, मैत्रः चैत्रं ग्रामं गमयति इति अस्ति। गच्छति इति प्रयोगे उत्तरदेशसंयोगानुकूलव्यापारः अथवा एतावत् मास्तु गमनानुकूलव्यापारः। तस्मात् व्यापारात् निष्पन्नं फलं ग्रामप्राप्तिः। अतः तस्य प्राप्तेः आश्रयः वर्तते ग्रामः इति कृत्वा ग्रामस्य कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इति सूत्रेण। अतः कर्मसंज्ञायां द्वितीया विभक्तिः ग्रामं गच्छति इति निष्पन्नम्। अधुना एषः यः गम इति निजरहितः धातुः एतस्मात् निष्प्रत्ययः कृतः, तर्हि गमयति इति निष्पन्नम्। गमयति इति प्रयोगे किं भवति? चैत्रः मैत्रम् अथवा मैत्रः चैत्रं ग्रामं गमयति इत्यत्र गमयति नाम कः अर्थः? गमनानुकूलव्यापारानुकूलव्यापारः। केवलं गमधातोः अर्थः गमनानुकूलव्यापारः। गमयति इत्यत्र निजन्तः वर्तते, गमि इति निजन्तः। गच्छति इत्यत्र धातुः गम, गमयति इत्यत्र धातुः गमि। गमधातोः अर्थः गमनानुकूलव्यापारः, गमि इति निजन्तधातोः अर्थः गमनानुकूलव्यापारानुकूलव्यापारः। अतः गमनानुकूलव्यापारानुकूलः व्यापारः एकस्मिन् प्रयोजके अस्ति। अत्र चैत्रः गमयति चेत् चैत्रे गमनानुकूलव्यापारानुकूलव्यापारः अस्ति। एतेन व्यापारेण फलं किं? चैत्रस्य ग्रामप्राप्तिः। अतः व्यापारानुकूलव्यापारे अथवा व्यापारात् निष्पन्नं फलं चैत्रे अस्ति इति कृत्वा चैत्रस्यापि कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इति सूत्रेणैव सिद्ध्यति। तर्हि गतिबुद्धि इति सूत्रं कुतः इति शङ्का। तस्य समाधानमपि तत्र उक्तं। नियमार्थम् इति अन्येषां धातूनां प्रयोगे तथा नाम कथम् उदाहरणं पाचयति? पुत्री रोटिकां
पचति माता पुत्र्या रोटिकां पाचयति माता पुत्र्या रोटिकां पाचयति इति भवति न तु तत्र पुत्री इत्यस्य पुनः कर्मसंज्ञा माता पुत्रीं रोटिकां पाचयति इति प्रयोगः न स्यात् तदर्थं गतिबुद्धि इति सूत्रम् आरब्धम् इति विषयः तत्र अधीतः बालमनोरमायां स एव अत्रापि प्रसङ्गः सर्वैः स्मृतो वा सः प्रसङ्गः संशयः अस्ति वा अत्र तर्हि निजन्तस्थले एकः सामान्यव्यापारः अपरः प्रयोजकव्यापारः व्यापारद्वयमस्ति इति कृत्वा फलद्वयं भवति फलद्वयस्यापि फलाश्रयद्वयं भवति अतः उभयत्रापि कर्तुरीप्सिततमं कर्म इति सूत्रेणैव कर्मसंज्ञा सिद्धा तर्हि गतिबुद्धि इति किमर्थमिति चेत् नियमार्थमिति पठितम् कः नियमः एतेषाम् एव धातूनां निजन्ते केषां गत्यर्थकाः बुद्ध्यर्थकाः भोजनार्थकाः एवं शब्दकर्मकाः अकर्मकाः धातवः एतेषां निजन्ते एव निजरहिते यः कर्ता तस्य कर्मसंज्ञा इति वक्तुम् अर्थात् तदितरत्र तथा कर्मसंज्ञा न भवति इति नियमः सम्पन्नः तस्मिन् प्रसङ्गे अत्र कः अन्वयः कथम् अन्वयः इति चेत् दुह्यादीनाम् अन्तर्भूतनिजर्थत्वात् कर्तुरीप्सिततमं कर्म इति सूत्रेणैव कर्मसंज्ञा गवादीनां सिद्धा परन्तु नियमः कश्चन उक्तः खलु निजन्तानां विषये कः नियमः गत्यर्थानां गत्यादीनां प्रयोगे एव कर्मसंज्ञा भवति इति नियमः कश्चन उक्तः सः नियमः दुह्यादिविषये दुहादीनां धातूनां प्रयोगे न प्रवर्तते वा इति प्रश्नः चेत् न प्रवर्तते कुतः सः नियमः कुत्र निजन्तविषये एव सः नियमः अधुना अत्र दोग्धी इति दुहधातुः केवलः धातुः प्रयुक्तः सः न तु निजन्तः निजन्त सजातीयेषु एव नियमः प्रवर्तते विजातीयेषु न प्रवर्तते निजन्ताः प्रयुक्ताश्चेत् तत्र गत्यर्थकानां प्रयोगे एव कर्मसंज्ञा भवति इति नियमः दुह्यादयस्तु अत्र निजन्ताः एव न प्रयुक्ताः केवलधातवः प्रयुक्ताः तत्र कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा उभयत्र सिद्ध्यति अन्तर्भूतनिजर्थत्वात् इति उक्तत्वात् सः नियमः अत्र न सङ्घटते इति वदति विषयः अवगतः सर्वैः यदि नावगतः तर्हि पुनः तस्य विवरणं श्वः पठिष्यामः तदनन्तरं कारिका अस्ति करणस्य स्वकक्षायां न प्रकर्षाश्रयो यथा एतां कारिकां पुनः श्वः वयं पठामः अत्र समापयामः।